ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जलशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अमुष्य विद्या रसनाग्रनर्तकी त्रयीव नीताङ्गगुणेन विस्तरम्। अमुष्य अमुष्य विद्यारसनाग्रनर्तकी त्रयीव नीताङ्गगुणेन विस्तरम्। अमुष्य विद्यारसनाग्रनर्तकी त्रयीव नीताङ्गगुणेन विस्तरम्। अगाहताष्टादशतां जिगीषया नवद्वयद्वीपपृथग्जयश्रियम् श्रियाम्। अगाहतास् अगाहताष्टा अगाहताष्टादशतां जिगीषया नवद्वयद्वीपपृथग् श्रियाम् अगा अगाहताष्टादशतं दशतां जिगीषया नवद्वयद्वीपपृथग् जयश्रियाम् अमुष्य अ, विद्या रसनाग्रनर्तकी त्रयी इव अ, नीताङ्गगुणे नीता नीतान् नीतान् नीता नीता ओ अङ्गगुणेन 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 विस्तरम् अगाहता अगाहत अगाहत अष्टादशतां जिगीषया द्वीपपृथक् जयश्रियाम् सर्वम् एकमेव नवद्वयद्वीपपृथग्जयश्रियाम्। नवद्वयद्वीपपृथक् जयश्रियाम्। अ, अत्र क्रियापदम् अस्ति अगाहत अगाहत। नाम किम् अप्राप्नोत् इत्यस्मिन् अर्थे अभजत इति। हम्म, का काम् अगाहत। अ, न अष्टादशतः नवद्वय एतदेव वा नवद्वयद्वीपपृथग् जयश्रियाम् न तत्तु बृहत् अस्ति तत् पदम्। षष्ठी अस्ति जयश्रियाम् इति षष्ठी ओ द्वितीया ओ नास्ति। ओ प्रियम् इति भवेत् खलु श्रीशब्दस्य। आमाम्। तत्र अष्टादशताम् एव वा? एवं का अष्टादशताम् अगाहत। आ, आ, वि, विस् तत्र अत्र किं वदामः एतानि नास्ति वा विशेषणानि नास्ति वा? न पश्यतु नाम का काम् अगाहत अष्टादशताम् अगाहत का अष्टादशताम् अगाहत विद्या। आ, विद्या विद्या हम्म, कथं भूता ओहो सा। अवगतम् अवगतम् अष्टादशतां विद्या अष्टादशताम् अगाहत हम्म, जिगीषया जिगीषया अष्टादशताम् कासां जिगीषया आ, कासां जिगीष एतत् नव नवद्वय नवद्वयद्वीपपृथग्जयश्रियां जिगीषया अष्टादशताम् अगाहत। सा विद्या कथं भूता। सा विद्या
अमुष्यः अमुष्य इति अधशब्दस्य षष्ठी भवति अस्य इत्यस्मिन् अर्थे। ओ अवगतम् अवगतम् रस रसान रसनाग्रनर्तकी हम्म। त्रयी त्रयी इव ओ त्रयी अर्थात् इव नीता नाम रसनाग्नवर्तकी नीता नीता रसनाग्नवर्तकी विद्या नीता का कम नीता आ, विस्तरं नीता विस्तरं विस्तरं विस्तरम् विस्तरं केन विस्तरं नीता अङ्गुणेन का इव त्रयी इव तर्हि आ, अमुष्य रसनाग्रनर्तकी विद्या अंगगुणे त्रयी इव अंगगुणेन विस्तरं नीता सती नवद्वयद्वीपपृथग्जयश्रियां जिगीषया अष्टादशताम् अगाहत। अमुष्य रसनाग्रनर्तकी आ, विद्या विस्तरां रसनाग्नर्तकी विद्या रसनाग्रनर्तकी विद्या आ, विस्त अंगगुणेन त्रयी अङ्ग इव त्रयी इव अङ्गगुणेन त्रयी इव हम्म, आ, विस्तरां विस्तरं आ, नीता सती सती आ, नवद्वयद्वीपपृथग् पृथग् जयश्रियां जिगीष जयश्रियां जिगीषया हम्म, अष्टादशताम् अगाहत हम्म। नलः किमर्थम् अपि प्रसिद्धः नलदमयन्ती कथा तु अस्ति एव अन्यत्र क्व नलस्य श्रूयते कीर्तिः आ, न अवगतं पुनः वदति वा नलः इति यदा श्रूयते आम् तदा अस्माकं यथा प्रसिद्धवार्तालापेषु नलस्य सन्दर्भः किमर्थम् आगच्छति कदाचित् आगच्छति वा इत्युक्ते मम मम मनसि तत्तु प्रेमगाथा इति वदामः खलु हम्म ट्रयम्फ् हम्म ओवर् हम्म दि आड्स् इति आङ्ग्लभाषायां वदति खलु तत्तु इत्युक्ते रामायणमिव अपि अस्ति किमर्थम् इत्युक्ते तत्र रामस्य सीतायाः च हम्म आ, तत्र ते न मिलन्ति खलु एवं। तथा तथा इव एतदपि अस्ति इति आ, मनसि आगच्छति आम् नलस्य अनन्तरं महाभारते अपि एतत् आगच्छति खलु इत्युक्ते युधिष्ठिरः सत्यं आ, का कस् न न का अहं तावत्पर्यन्तं न गच्छामि श्रूयताम् आम् नलस्य भीमेन सह कदाचित् शब्दः श्रूयते आम् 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 नलभीमुलु नलभीम पचने किमस्ति पाकः आ पाकः नलः भीमश्च पाकनिपुणौ इति प्रसिद्धम् अतः आमाम् नलभीमपाकः इति उच्यते आम् यदि सम्यक् यदि कश्चित् पुरुषः सम्यक् पचति कथमस्ति इत्युक्तौ नलभीमपाकवदस्ति इति उच्यते तर्हि नलस्य प्रसिद्धिः कस्मिन् विषये अस्ति इत्युक्तौ पाकविषये अस्ति हम्म। इदानीं तद् अत्र उच्यते किञ्चित् तत् अन्यच्च द्वयमपि पूर्वस्मिन् श्लोके तस्य चतुर्दशविद्यास्थानेषु कथं सम्यक् नाम प्रतिभा अस्ति इति तर्हि अस्य रसनाग्रनर्तकी विद्या अंश नाम अस्य नलस्य या रसनाग्रनर्तकी नाम रसनेन्द्रियं नाम किं जिह्वा हम्म रसना नाम जिह्वा जिह्वायाः अग्रे नर्तनं करोति सा विद्या अ, तर्हि द्वयं भवति जिह्वाग्रे नर्तनं नाम किं जिह्वया किं ज्ञायते रसः ज्ञायते तर्हि पाकस्य विद्या कुत्र ज्ञायते सम्यक् अस्ति नास्ति इति पाकः सम्यक् अस्ति इति नास्ति इति कदा ज्ञायते यदा मुखे जिह्वायां स्थाप्यते तदा जिह्वया एव ज्ञायते तर्हि हम्म सा विद्या रसनाग्ननर्तकी विद्या इत्यनेन द्वयम् अपि स्वीकर्तुं शक्यते एकं तु भवति पाकः
द्वितीयं भवति विद्या कथं भवति इत्युक्तौ मुखे एव खलु भवति विद्या। आमां। तर्हि सा विद्यापि विद्यापि विद्या इति शब्देन पाकविद्या पाकविद्या एवमेव वेदादिविद्या इत्यपि स्वीकर्तुं शक्यते। तर्हि अत्र वेदविद्या या अस्ति सा इदानीम् उपमानरूपेण स्वीकृता। यथा इदानीम् उपमानेन कथं सम्बन्धः, रसनाग्ननर्तकी विद्या नाम सा विद्या नाम विद्या इत्यनेन प्रकृते भारती इति स्वीक्रियते। वाग्विद्या या अस्ति सा अङ्गगुणेन विस्तरं नीता, सा विद्या त्रयी इति उच्यते। त्रयी विद्या न, त्रयी नाम किम् इति वेदस्त्रयस्त्रयी इति वेदास्त्रयस्त्रयी इति अस्ति खलु अमरकोशे। आमामाम्। तर्हि वेदविद्या त्रयी विद्या इत्यनेन, सा त्रयी विद्या अङ्गगुणेन विस्तरं नीता। अङ्गगुणेन नाम किम्, अङ्गानि कानि भवन्ति, किं चत्वा शिक्षाकल्पो व्याकरणं निरुक्तं हा छन्दः षट् षट्। ज्योतिष षडङ्गानि भवन्ति। हा, तावदेव न, इतोपि उपवेदाः इत्यपि सन्ति। अस्माकं यथा वा चतुर्दशविद्यास्थानानि इति कश्चन नाम काचित् गणना, क्लासिफिकेशन् आफ् विद्यास्, तद्वत् अष्टादश विद्यास्थानानि इत्यपि सन्ति। अष्टादश विद्यास्थानेषु किमन्तर्भवति इत्युक्तौ किं किमस्ति, आयुर्वेदो धनुर्वेदो गान्धर्वश्चेति ते त्रयः अर्थशास्त्रं चतुर्थं तु विद्या ह्यष्टादश स्मृताः इति। आयुर्वेदः धनुर्वेदः गान्धर्ववेदः अर्थशास्त्रम्, इदं हम्म। चतुष्टयम् अपि चतुर्दश इत्यनेन किं मेलयित्वा किं भवति, अष्टादश भवति। नाम चत्वारः वेदाः, षडङ्गानि, मीमांसा न्याय धर्मशास्त्रपुराणानि आहत्य चतुर्दश। आयुर्वेदः किम्, आयुर्वेदः गान्धर्ववेदः धनुर्वेदः अनुष्टुप्। अर्थशास्त्रम् इति आहत्य अष्टादश। तर्हि अत्र गान्धर्ववेदः इत्युक्ते किम्? सङ्गीतशास्त्रम्, सङ्गीतशास्त्रम्, अस्तु अस्तु। गान्धर्ववेदः नाम सङ्गीतशास्त्रम्। तर्हि तर्हि इदानीं किं जातम्, अङ्गगुणेन नाम अङ्गाः नाम किम्, एते सर्वे, एताः सर्वाः विद्याः, षडङ्गानि मीमांसा न्याय धर्मशास्त्रपुराण उपवेदाः इति आहत्य अङ्गाय। अङ्गानां गुणेन नाम अङ्गगुणेन नाम तेषां सह विस्तरं नीता सा त्रयी विद्या, नाम अष्टादशत्वं तस्य नीता सति, नाम एतैः सह मिलित्वा तस्य अष्टादशताम् अगाहत, ओ अष्टादशतां तस्य किं किं विद्यायाः अष्टादशत्वं किं प्राप्नोति। हम्म? अवगतम्। तद्वत् तर्हि पाकविद्यास्थले त्रयी इव इयं रसनाग्ननर्तकी विद्या का, पाकविद्या। पाकविद्यायाः सूदविद्या इत्यपि संज्ञा, सूदविद्या। सूदः नाम पाचकः, सूदस्य विद्या, पाचकस्य विद्या पाकविद्या इत्यभिप्रायः। तर्हि तस्य विद्या या अस्ति, अस्याः अष्टादशत्वं कथं सम्भवति इति चेत् तत्र षड् गुणाः सन्ति, षड् रसाः, रसाः कति, षड्, केते, हम्म। मधुराम्ल लवण कटु कषाय तिक्तभेदात् षड् रसाः। तेषाम् अङ्गगुणेन इत्यनेन प्रकृते किं स्वीक्रियते इत्युक्तौ गुणशब्दस्य मल्टिप्लिकेशन्। अङ्गानां गुणः कः भवति इत्युक्तौ तेषाम् अवस्थात्रयमुच्यते। किमिति, किम्, आधिक्यं न्यूनत्वं समत्वम्। हम्म? आ, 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 उल्बाण उल्बाणम् अनुल्बाणं समत्वम् इति त्रैरूप्यं तस्य। उल्बणत्वं नाम किम्, आधिक्यम्, अनुल्बणत्वं नाम न्यूनत्वं, समत्वं नाम किं भवति, उच्यते खलु लवणम् अधिकमस्ति, कटु हा अधिकमस्ति, अथवा न्यूनमस्ति, नास्ति, हा। सम्यक् अस्ति। अथवा तर्हि एतेषु षड्रसेषु इदमस्ति आधिक्यं न्यूनता, न्यून अधिक समभावः इति त्रयः तिस्रः अवस्थाः। तर्हि अङ्गानाम् एतादृशगुणेन विस्तरं नीता सा पाकविद्या, नीत्वा तस्य अष्टादशत्वं, 6 into 3
18। अष्टादश। तर्हि स पाकविद्यायाः अष्टादशत्वं प्राप्नोति। कथम् इति चेत् नवद्वयद्वीप पृथक् जयश्रियां जिगीषया अष्टादशत्वं। तर्हि इदानीं नवद्वयं नाम किम्? अष्टादश, 9 टूस् 18। आ, एवमेव नवद्वयद्वीप, यथा इदानीं नवद्वयद्वीप, द्वीपः नाम किम्? ऐलण्ड्। आम्। नवद्वय नवद्वयद्वीपस्य नाम प्रत्येकमपि पृथक् पृथक् नाम किं? प्रत्येकमपि अष्टादश यदि किं द्वीपाः भवन्ति, तेषां जयश्रियां जिगीषया नाम तेषां जयेन यथा वा अष्टादशत्वं प्राप्नोति। नाम किं भवति? द्वीपाः सन्ति इति चिन्तयतु। अष्टादशद्वीपानां जयेन किं भवति? नाम आहत्य प्रत्येकस्यापि जयेन अष्टादशत्वं प्राप्नोति। प्रत्येकस्यापि नवद्वयस्य जयेन अयं राजा खलु। तर्हि आम्। तस्य सर्वदा श्रियया सह सम्बन्धः सम्पाद्यते। तर्हि राजा यथा वा नवद्वयद्वीप पृथक् किं पृथक् जयश्रियां जिगीषया नाम अथवा नवद्वयद्वीपानां जिगीषया अष्टादशत्वं प्राप्नोति, तद्वत् इयं विद्या अपि अष्टादशत्वं प्राप्नोति। इदानीं नवद्वयमित्यनेन अत्र अष्टादश विद्याः इत्यपि स्वीकर्तुं शक्यन्ते न, अथवा अष्टादश एवं रूपेण रसाणां तत्र अवस्थाभेदेन अष्टादशत्वं। तर्हि एतेषां जिगीषया नाम किं? विद्यानां जिगीषा अथवा रसाणां जिगीषा इत्यस्य अभिप्रायः कः? विद्यानां जिगीषा नाम तस्य नैपुण्यं, तस्य नैपुण्यं नाम विद्यां स्वीकृत्य यदि अन्वयः कर्तव्यः, पूर्वं तु चतुर्दशविद्यानाम् उक्तं, तस्य किं प्राबल्यं नाम तत्र तस्य नैपुण्यमस्ति इति। अपराः अपि चतस्रः विद्याः तस्य सन्ति इति वक्तव्यम् अत्र। अथवा यदि षण्णां रसानां यद् अवस्थात्रयमस्ति, तेषाम् उपरि जिगीषा नाम किं? सः सम्यक् जानाति तेषां विषये कथं समत्वं भवेत्, किं क्रियते चेत् अधिकं भवति, किं क्रियते चेत् न्यूनं भवति। तर्हि सः पाकशास्त्रेपि निपुणः इति अनेन लभ्यते। अवगतम्? हम्म। अवगतम्। हम्म। अत्र अमुष्य इति पदस्य अर्थः कः? अस्य इत्यर्थः। ओ, तदेव अस्तु। आ, अम् अ- शकारान्तशब्दं वा नो चेत् तथा नास्ति वा? अधःशब्दः खलु? अधःशब्दः नास्ति वा? इत्युक्ते मया न दृष्टं पूर्वं, तदेव तदर्थं प्रश्नः। अस्तु। हम्म। आ, र, आ, अधःशब्दस्यैव। रसनाग्रनर्तकी। अमुष्य अनयोः एनयोः अमीषाम्, अमुष्य अमुयोः अमीषाम्, हम्म। असौ अमु अमी इति भवति खलु? असौ शब्दस्य वा? न, अस्तु अस्तु। असौ इति अधःशब्दः नाम। हम्म। रसनाग्रनर्तकी। आ, हम्म। र- तत्र रसनः इति रसना पदस्य इति आ, आकारान्तस्य इति। रसना इति पदस्य किमपि अस्ति वा नो चेत्? रसना नाम किं? रसनेन्द्रियम् इत्युच्यते, जिह्वा। अस्तु। रस रसनायाः अग्रे, हम्म। रसनाग्रे, हम्म। आ, रसनाग्रे नर्तयति इति रसनाग्रनर्तकी। नर्तयति इति रसनाग्रनर्तकी। हम्म। अस्तु। त्रीवन् नवद्वयद्वीप पृथक् जिगीष पृथक् जयश्रियाम्। नवद्वयम् इति एकमेव पदं वा? नवस्य नवस्य द्वयं वक्तुं शक्यते। नवस्य द्वयं, नवद्वयं। हम्म। आ, द्वयस् नव नवद्वयाश्च ते द्वीपाश्च। नवद्वयाश्च ते द्वीपाश्च, नवद्वयद्वीपाः। हम्म। आ, प- पृथक् इत्युक्ते प्रकृति अव्ययम्।
अव्ययम् समूहः नवद्वयद्वीपानां पृथक्। आ, समूहः इति अर्थः वा? पृथक् नाम इण्डिपेण्डेण्ट्लि इत्यर्थः। अस्तु अस्तु। हम्म, नवद्वयद्वीपानां पृथक्। हम्म। नवद्वयद्वीपा द्वीप द्वीप पृथक्। पृथक्। तद् ते जयस्य श्रीः जयश्रीः। जयस्य श्रीः जयश्रीः। पृथक् च सा जयश्रीश्च पृथक् जयश्रीः। पृथक् च सा जयश्रीश्च पृथक् जयश्री। तासां पृथक् जयश्रिया। तासां पृथक् जयश्रियाम्। अस्तु। तदनन्तरम् तावदेव। अष्टादशताम् इति तत् प्रत्ययमेव अष्टादश। अगाहत इति गाः विलोडने इति धातुः। न वस्तुगत्या गा इदं किम् अस्य किं साक्षादर्थस्तु भवति अवगाहनं नाम किं नद्यां निमज्जनम्। हम्म। अवगाहस्नानमित्युच्यते। अवगाहस्नानं नाम सर्वांशे नद्याम् अन्तः प्रविश्य बहिरागमनं, तद् अवगाहनम् इति उच्यते। हम्म। किन्तु प्रकृते सः अर्थः नास्ति, प्रकृते सन्दर्भानुरोधेन अर्थः परिवर्तनीयः इति अभिप्रायः। अस्तु। हम्म। एकवारं श्लोकं पठतु। अमुष्य विद्यारसनाग्रनर्तकी त्रयी त्रयीव नीताङ्गगुणेन विस्तरम् अगाहताष्टादशतां जिगीषया नवद्वयद्वीपपृथग्जयश्रियाम्।